ॐ श्री हनुमत्कवचम्। ॐ अस्य श्री हनुमत्कवचस्य रामचन्द्र ऋषिः वीर हनुमान् देवता अनुष्ठुप् छन्दः मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः श्रीरामकिङ्कर इति कीलकम् मम सर्वरक्षार्थम् श्री हनुमत्कवचस्तोत्र जपे विनियोगः। कवचम् ध्यायेद्बालदिवाकरद्युतिनिभम् दीवारिदर्पापहम् देवेन्द्रप्रमुखप्रशस्तयशसम् देदीप्यमानम् रुचा सुग्रीवादि समस्तवानरयुतम् सुव्यक्ततत्त्वप्रियम् संरक्तारुणलोचनम् पवनजम् पीताम्बरालङ्कृतम् हनूमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षघ्नः पातु सागरपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये तु पावनिः लङ्काविदाहकः पातु सर्वापद्यो निरञ्जनः सुग्रीव सचिवः पातु मस्तके वायुनन्दनः भालम् पातु महावीरो भ्रुवोर्मध्ये निरञ्जनः नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रम् हरीश्वरः पातु कण्ठम् तु दैत्यारिः स्कन्दौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तु चरणायुधः लङ्काविदाहकः पातु पृष्ठदेशे निरन्तरम् नाभिं च रामदूतस्तु कटिम् पात्वनिलात्मजः गुह्यम् पातु महाप्राज्ञः सक्थिनी च शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः
अचलोद्धारकः पातु पादौ भास्कर सन्निवः अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलिः सदा सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवान् हनूमत्कवचम् यस्तु पठेद्विद्वान् विचक्षणः स एव पुरुषश्रेष्ठो भुक्तिम् मुक्तिम् च विन्दति त्रिकालमेककालम् वा जपेन्मासत्रयम् पुनः सर्वान् कामानवाप्नोति ऐश्वर्यम् जयमाप्नुयात् नाभिमात्रजले स्थित्वा सप्तवारम् पठेद्यदि क्षयापस्मार कुष्ठादि तापज्वरनिवारणम् देवालयेष्वत्थमूले स्थित्वा पठति यः पुमान् स पुमान् जयमाप्नोति सङ्ग्रामे च स्थलान्तरे यः करे धारयेन्नित्यम् सर्वान् कामानवाप्नुयात् लिखित्वा पूजयेद्यस्तु स पुमान् जयमाप्नुयात् शृङ्खलाबन्धने यस्तु इमम् जपति मानवः तत्क्षणम् मुक्तिमाप्नोति कारागेहे तथैव च भूर्जपत्रे लिखित्वाशु बुध्नीयात्कण्ठदेशतः सर्वकार्यफलम् तेषाम् सर्वत्र विजयो भवेत् सर्वत्र विजयो भवेत् सर्वत्र विजयो भवेत्।